तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं
गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं
सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं
विदुरे विकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरे विकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरे विकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरे विकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरे विकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरे विकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरे विकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरे विकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरे विकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरे विकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरे विकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं
मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं
परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं
त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं त्रैवेदिसारं परब्रह्मसारं मुनिज्ञानिकारं विदुरेविकारं सदा ब्रह्मरूपं गणेशं नमामः। तमः सतोमहारिणं जनाज्ञानहारं